वेद सब सत्य विद्याओं का पुस्तक है। वेद का पढ़ना पढ़ाना और सुनना सुनाना सब आर्यों का परम धर्म है। ओम स्तुता मया वरदा वेद माता प्रचोदयन्तां पावमानि द्विजानाम् आयुः प्राणं प्रजां पशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा व्रजत ब्रह्मलोकम्। इदानीं वेदपाठो भविष्यति। अद्य ऋग्वेदस्य प्रथमं मण्डलस्य 91.100तमं सूक्तस्य पाठो भविष्यति। पाठमान मन्त्रस्य कङ्कतो न कङ्कतोऽथो इत्येतानि प्रथमानि पदानि सन्ति। अब वेद पाठ होगा आज ऋग्वेद के प्रथम मंडल के 191 में सूक्त का पाठ किया जाएगा। पाठ किए जाने वाले मंत्र के कंकतो न कंकतोथो ये प्रारंभिक पद हैं। इस सूक्त के ऋषि हैं अगस्त्य, देवता अबोसधि सूर्या, छंद 1 का उष्णिक, 2 का भूरी उष्णिक, 3 और 7 का सौराट उष्णिक, 4, 9 और 14 का विराट अनुष्टुप, 5, 8 और 15 का निश्चित अनुष्टुप, 6 का अनुष्टुप, 10 और 11 का निश्चित ब्राह्म्यनुष्टुप, 12 का विराट ब्राह्म्यनुष्टुप, 13 का विराडुष्णिक और 16 का भूरिक अनुष्टुप। स्वर है 1 से 3 और 7 का तथा 13 का ऋषभ, 4 से 6, 8 से 12 और 14 से 16 का गांधारा। ओम कंकतो न कंकतोथो सती न कंकतः द्वाविति प्लुषि इति न्यदृष्टा अलिप्सत। ओम अदृष्टान् हन्त्यायत्यथो हन्ति परायति अथो अवघ्नति हन्त्यथो पिनष्टि पिंसति। ओम सरासः कुशरासो दर्भासः शैर्या उत मौञ्जा अदृष्टा वैरिणाः सर्वे साकन्यलिप्सत। ओम निगावो गोष्ठे असदन्नि मृगासु अवीक्षत निकेतवो जनानां न्यदृष्टा अलिप्सत। ओम एत उच्चे प्रत्यदृश्रन् प्रदोषं तस्करा इव अदृष्टा विश्वदृष्टा प्रतिबुद्धा अभूतन। ओम द्यौर्वः पिता पृथिवी माता सोमो भ्राता दितिः स्वसा अदृष्टा विश्वदृष्टास्तिष्ठते लयता सुखम्। ओम ये अंश्या ये अंग्या सूचिका ये प्रकंकताः अदृष्टाः किंचनेह वः सर्वे साकं निजस्यत। ओम उत्पुरस्तात् सूर्य एति विश्वदृष्टो अदृष्टः अदृष्टान् सर्वान् जम्भयन् सर्वाश्च जातु धान्यः। ओम उदपप्त दशौ सूर्यः पुरु विश्वानि जुर्वन् आदित्यः पर्वतेभ्यो विश्वदृष्टो अदृष्टः। ओम सूर्ये विषमासजामे धृतिं सुरावतो गृहे शोचिन्नु न मरातिनो वयं मरा मारे अस्य ओयोजनं हरिष्ठा मधुत्वा मधुला चकार। ओम इयत्तिका शकुंतिका सका सजघा स ते विषं शोचिन्नु न मरातिनो वयं मरा मारे अस्य योजनं हरिष्ठा मधुत्वा मधुला चकार। ओम त्रिसप्त विस्फुलिंगका विषस्य पुष्पमक्षन्। ताश्चिन्नु न मरन्ति नो भयं मरा मारे अस्य योजनं हरिष्ठा मधुत्वा मधुला चकार। ॐ नवानां नवतीनां विशस्य रोपुषीणां सर्वासामग्र भङ्नामारे अस्य योजनं हरिष्ठा मधुत्वा मधुला चकार। ॐ त्रिसप्तमयूर्यः सप्त स्वसारो अग्रुव तास्ते विषंवीजभ्रिर उदकं कुम्भिनीरिव यतक कुसुम्भक कुम्भिनीरिव। ॐ यत्तक कुसुम्भकस्तकं भिनत् म्यदूयस्मना ततो विषं प्रवापृते पराचिरनुसंवत। ॐ कुसुम्भकस्तदब्रवीत् गिरे प्रवर्तमानकः वृश्चिकस्यारसं विषमरसं वृश्चिक ते विषम्। अथ श्रद्धा सूक्तम्। ॐ श्रद्धयाग्निः समिध्यते श्रद्धया हूयते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि। ॐ प्रियं श्रद्धे ददतः प्रियं श्रद्धे निदासतः प्रियं भोजेषु यज्वस्विदममोदितं कृधि। ॐ यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिः एवं भोजेषु यज्वस्वस्माकमुदितं कृधि। ॐ श्रद्धां देवा यजमाना वायुगोपा उपासते श्रद्धां हृदय याकूत्या श्रद्धया विन्दते वसु। ॐ श्रद्धां प्रातरहवामयि श्रद्धां मध्यन्दिनं परि श्रद्धां सूर्यस्य निमृचि श्रद्धे श्रद्धा पयेहनः इति श्रद्धासूक्तम् इति वेदपाठः।